गं गणपते नमः। ॐ गं गणपते नमः। अथ कीलकम्। ॐ श्रीकीलकमन्त्रस्य शिवऋषि अनुष्टोभ चन्द्र श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमः चण्डिकाय। मार्कण्डेयवाच ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः। सोमाधर्धचारिणे सर्वमेधद्विजानियन्त्रमन्त्राण भीकीलकं सोऽपि क्षेत्रं वापं नोऽब्धिशब्दं जाप्यत तत्पर सिद्ध्यन्ति उच्चाटनादीनि वस्तूनि सकलान्यपि एतेन हेतुवता देवी हेतोत्मातेन संसिद्ध्यति। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जापेन सिद्धयेत्। सर्वमुच्चाटनादिकं समग्राणि अपि सिद्धयन्ति लोकसंगामिमां हरं कृत्वा निमन्त्र यामास सर्ववेव इदं शुभं रोदवै चण्डिकाय दूतज गुप्तचकार समाप्तिर्न च पुण्यस्य यथा यथा वन्ययन्त्राणां सोऽपि क्षेमं वाप्नोति सर्वमेव संशय। कृष्णायां वा चतुर्थ्यामष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्ये येषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितं यो निर्कीलका विधयायेन निजपति संस्फुटं न चेत् स गणसोऽपि गन्धर्वो जायते नरः न चैवाप्य तस्य भयं क्वापि जायते नामृतवशं याति मृतो मोक्षं वप्नायुतात्। ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधे सौभाग्यादि च यत्किञ्चित् दृश्यते ललाजने तत्सर्व तत्प्रसादेन तेन जाप्यमिदं शुभं शनैः जाप्यमाने अस्मिन् शोधे सम्पत्तिरुच्यते भवत् एव समग्रापि ततः प्रारभ्यमेव ऐश्वर्यप्रसादेन सौभाग्यारोग्यमा सम्पदं शत्रुहानि परो मोक्षः स्तूयते साधकी जन। ओम इति देव्या कीलक स्तोत्रम संपूर्ण